सर्वेभ्यो नमो नमः। मम नाम रिंकी मल्लिक। अहम केंद्रीय संस्कृत विश्वविद्यालय श्री सदाशिव परिसर शिक्षाशास्त्री प्रथम वर्षे ब विभागे पठामि। शिक्षाशास्त्री वर्षे पञ्चपत्राणि सन्ति। तर्हि मम पत्रम् अधुना मम चर्चितपत्रमस्ति संस्कृतशिक्षणं। तर्हि संस्कृतशिक्षणस्य विभिन्नानि विषयाः अन्विति भवति। तर्हि मम चर्चितविषयमस्ति संस्कृतशिक्षणस्य सामान्यसिद्धान्ताः के सन्ति तासां विषये अहं किञ्चित् स्वल्परूपेण वदामि। तर्हि संस्कृतशिक्षणस्य सामान्यसिद्धान्ताः। तर्हि प्रथमः भवति स्वाभाविकतायाः सिद्धान्तः, द्वितीयं भवति अभ्याससिद्धान्तः, तृतीयं भवति रुचिः सिद्धान्तः, चतुर्थं भवति सक्रियताया सिद्धान्तः, पंचमं भवति मौखिककार्यस्य सिद्धान्तः, षष्ठं भवति अनुपाकस्य क्रमस्य च सिद्धान्तः, सप्तमं भवति बहुमुखी सिद्धान्तः, अष्टमं भवति स्वतन्त्रताया वैयक्तिकभिन्नतायाः च सिद्धान्तः, नवमी भवति भावात्मक अभिव्यक्तिः सिद्धान्तः, दशमी भवति एकता सहभागितायाः सिद्धान्तः। तर्हि संस्कृतशिक्षणस्य सामान्यसिद्धान्ते बहूनि सिद्धान्तानि सन्ति। तर्हि प्रथमे अहं प्राकृतिकसिद्धान्तविषये किञ्चित् पञ्चकारणानि वदामि। तर्हि प्रथमं भवति संस्कृतशिक्षणस्य प्रवृत्तेः मानवजीवनस्य एका स्वाभाविकी प्रवृत्तिः अस्ति। द्वितीयं भवति यदि शैशवे एव संस्कृतशिक्षणस्य प्रयासः क्रियते तर्हि छात्रः सहजतया संस्कृतम् अधीते। संस्कृतशिक्षणस्य शिक्षणाय चतुर्णां कौशलां भवति, यथा श्रवणकौशल, भाषणकौशल, लेखनकौशल, पठनकौशल। इदानीं चतुर्णां कौशलानि सन्ति। तर्हि संस्कृतभाषायाम् अध्यापयितुं विद्यालये तादृशं वातावरणं कल्पनीयः येन छात्राः सरलतया संस्कृतस्य प्रति उत्सुकाः भवेयुः। अभ्यासार्थं प्रतिदिनं सरलश्लोकानां बालगीतानां च अनुवाचनं स्वस्वरवाचने कारयेत्। संस्कृतशिक्षकाः सरलसंस्कृते स्वविचाराः प्रकटयितुं छात्राणाम् उत्साहनं कुर्युः। तर्हि द्वितीयं भवति अभ्याससिद्धान्तः। तर्हि अभ्याससिद्धान्ते प्रथमं भवति संस्कृतभाषा शिक्षण अभ्यासः महती आवश्यकी वर्तते। पाठस्य शुद्ध उच्चारणसहित पुनः पुनः अभ्यासः करणीयः। रुचिपूर्वकं सतत अभ्यासः करणीयः। अभ्यासबाधकतत्त्वानि प्रति वैराग्यभावं दूरीकरणं भवति। संस्कृतशिक्षणाय दीर्घकालिक अभ्यासः भवति। अभ्यासः लिखितमौखिकरूपेण द्विविधं भवति। कठिनां वर्णानां छात्राणाम् उच्चारणं वाचनस्य च अभ्यासः भवति। व्याकरणसम्बन्धानां दोषाणां निवारणं। तर्हि प्रथमं भवति प्राकृतिकसिद्धान्तः, द्वितीयं भवति अभ्याससिद्धान्तः। तर्हि अधुना अहं तृतीयं सिद्धान्ते रुचेः सिद्धान्तविषये किञ्चित् वदामि। रुचेः सिद्धान्तः प्रथमम् आयाति विद्यालयस्य वातावरणं छात्राणां रुचिपूर्णं भवति। छात्राः यतिः अधिकाधिककालं विद्यालये यापयन्ति तेषां भाषा अध्ययनम् अधिकस्तरं भवति। संस्कृतव्यावहारिकभाषा न भवति, तदर्थम् अध्ययनं विद्यालये सम्भवति। विद्यालये संस्कृत अध्ययनं रुचिपूर्णं भवति। यदि संस्कृतं रुचिपूर्णं न भवेत् तर्हि छात्राः संस्कृत अध्ययनं परित्यजति। अन्ताक्षरी, वादविवाद, भाषण, निबन्धलेखनं, स्वाक्षरवाचनं पाठ्यसहगामी क्रियया संस्कृतशिक्षणं रुचिकरणं भवति। तर्हि चतुर्थं भवति मौखिकसिद्धान्तः। तर्हि संस्कृतशिक्षणस्य कार्यं श्रवणेन्द्रियाणां जिह्वया च आरभ्यते। द्वितीयं भवति छात्राः प्रारम्भिकश्रवणस्य भाषणस्य च अभ्यासं कुर्वन्ति। तृतीयं भवति वाचनं लेखनं च भवति। पञ्चमं भवति शब्दानाम् अवबोधनं दृष्ट्वा श्रवणं महत्त्वपूर्णं भवति। तर्हि छात्राणां श्रवणं मननं इत्यादिक्रमे विभिन्नानि मानवः ज्ञातवान् भवति। तर्हि मौखिकसिद्धान्तः मौखिकक्रियामध्ये इयं तत्त्वानि आयाति। लिखितकार्यं मौखिककार्यम् आधारतया स्यात्। एवम् उपायेन
छात्राः सक्रिय उच्चारणसिद्धान्त व्याकरणस्य अनुवादस्य च अवगता भवति। इदानीं भवती शैक्षिकशिक्षणस्य विभिन्नानि सिद्धान्तानि वर्तन्ते।